घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतं। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतं। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणि धृतबुद्धिकरे देवी त्राहि मां शरणागतं। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतं। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतं। रूं रूं करमयी देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतं। बुद्धिं देहि यशो देहि कवित्वं देहि देवि मे मूढत्वं च हरेर्देवी त्राहि मां शरणागतं। इन्द्रादिविलसद्वन्द्ववन्दिते करुणामयी तारे तारादिनाथास्ये त्राहि मां शरणागतं। अष्टम्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासैः सिद्धिमाप्नोति नात्र कार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि सङ्ग्रामे जाड्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति श्रीनीलसरस्वतीस्तोत्रम्।